बंबूः गुहासुहारसुरैन्यं भर्गो देवस्त्रीं हे धियो यो न प्रचोदयात् वो मापो ज्योतिरसं तं ब्रह्म भूद्भुवस्सूरों स्वाभ्यां शुभे शोभने मुहूर्ते अद्य ब्राह्मणवात् देशयतोराकल्पे वयोसन्त्र एकलिके एवंबा रेजुम्बोद्वीपे भर्तवर्षेवर्तकण्डे दण्डकारण्यस्य कृष्णा कावेर्योः आग्नेयदेशे शालवानसके बौद्धावतारे रामक्षेत्रे अस्मिन् वर्तमाने व्यवहारचान्द्रमाणेन श्रीमतो श्री विश्वावसनाम संवत्सरे कार्तिकमासे शुक्लपक्षे पौर्णमास्यायां वासः वासरस्तु बुधवासक्तायां शुभनक्षत्र शुभयोः शुभकरण एवं विशिष्टायां शुभतौ अस्माकं महामन्त्रस्य गोत्रोद्भवस्य पशुपलेटि गोत्रोद्भवस्य ईश्वरः नामधेयस्य धर्मकान्ताः उमादेव नामधेयस्य सुधीर कुमार नामधेयस्य तुलसी नामधेयस्य वामिका नामधेयस्य मणिदीप नामधेयस्य गोत्रोद्भवस्य मणिकण्ठ नामधेयस्य हेमलता नामधेयस्य शान्वी नामधेयस्य ऋग्वेद नामधेयस्य ज्ञानदा नामधेयस्य सकुटुम्बानां क्षेमस्थैर्यविजयवीर अभयायुः आरोग्यैश्वर्यावुद्धत्तं धर्मार्थकामर्मुष्य चतुर्साप्तं मनोभिष्टावसिद्धत्तम् उद्दिश्य ओं कलशस्थमुखे विष्णुः कण्ठे रुद्रसमास्थितः मूले सप्तस्थिता ब्रह्ममध्यामात्रगणास्थिताः कुक्षैतुस्सागराः सर्वे सप्तद्वीपावसुन्धराः ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणः अंगेश्च कलसां सर्वे कलसां देवमात्मानं च संप्रोक्ष्य आत्मानं च संप्रोक्ष्य पूजा द्रव्यानि च संप्रोक्ष्य विघ्नेश्वर नमस्कार जिसको पूल पట్టుకొని ओम सुमुखस्थैकरंत शाकविलो विरकन्निक हालं बोधनस्तवितो विघ्नराज योगनादिभ दोमगे दुर्गण अध्यक्षावाल चंद्रोजान वक्रतुंड सूर्पकन्ना हेरंबस्कंद ओदहा षोडशैतानि नाम नेत्पडेशुन्यादपे विद्यारंभे वाहेच प्रवेशेन्गमे तथा संग्रामे सर्वकारे शुद्धस्वज्ञाते महागणाधिपति ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकेन स्नानं समर्पयामि आप्यायस्तसमेतदेवस्तस्वं विष्णुं भव संगते क्षीरेण स्तपयामि रतिक्रावन्नो अकाशं स्तोरस्तस्वाजिनः सुरभिनोमकाग्रप्रणयोगं चिदारयितोऽज्ञास्तपयामि शुक्रमसि ज्योतिरसि तेजोसि देवोऽवस्तवितो गुणात्वच्छिद्रेण पवित्रेण सोऽसूरस्तरस्मिभिः आज्येन स्तपयामि मधुमधुवादारुतायते मनुष्यन्ति सिन्धवः माध्वेन सन्तोषरीः मदरत्तमतो श्रीमदत्पात्तुरमरान्नो वनस्पति मधुवागमस्तुर्माद्यर्गाव भवन्तर्मन्नास्तपयामि स्वादुपवस्य दिव्याजन्मने स्वादरिन्द्राय सवितनाम्ने स्वादमित्राय वरुणाय वायवे बृहत्परिवृतस्वागुमुञ्च संसार्गेण स्तपयामि वक्रतुण्डमहाकाय सूर्यकोटि समप्रभा कोटि सूर्य समप्रभा सर्वे देव सरकारे सर्वदा पात्रनमस्कारं समर्पयामि ओम सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णिकाय नमः लंबोदराय नमः उग्राय नमः विद्याराजाय नमः धूमकेतवे नमः पालचन्द्राय नमः वक्रतुण्डाय नमः सूर्पकन्नाय नमः हेरम्बाय नमः स्कन्दभुजाय नमः ओम लंबजटाय नमः विघ्नविनाशकाय नमः विनायकाय नमः दैमात्राय नमः सुमुखाय नमः ब्रह्मकाय नमः सन्मुखाय नमः कृतने नमः ज्ञानदीपाय सुगनिधे नमः सुराध्यक्षाय सुराविदे महागणपते मान्याय महामान्याय मुरात्मयाय पुराणं पुष्करं पुष्करणे नमः पुण्यकृते नमः अग्रगण्याय नमः अग्रपूज्याय अग्रगामिने मन्तपुरं जामि सर्वप्रभा सर्वस्य सर्वपाण्या सर्वकृत्य सर्वनेत्राय नमः सर्वसिद्धिप्रदाय सर्ववन्द्याय महाकालाय महाबलाय हेरम्बाय लंबजटाय महोदराय मरोट्काय मंत्राय मंगलाय ब्रह्मचार्याय प्राज्ञाय प्रमोदाय मोदकपतये दुर्मदे मरुपतये कामनीय कपतिस्ස ब्रह्मचारिणे ब्रह्मरूपिणे ब्रह्मविदेन ब्रह्मवन्दिताञ्चिष्टवेन विष्णुप्रयाम भक्तजीवदाय ऐश्वर्यदाय गुह्यदाय सिद्धसेवदाय विग्रहत्ते विराजय स्वराजय श्रीपते वाक्पते श्रीवते सुमंगारणे शिरोत्सलाय शिवप्रियाम शीघ्रकारणे शास्त्राय नंदनाय बलोद्धताय भक्तनिधे भावगम्याय महते मंगलदाय ब्रह्मचार्याय प्रवज्ञाय मोदकपतये दुर्मदे नमः ओम महागणाधिपतये नमः ध्यानावाहन धूपमाग्रापयामि दशाङ्गुणोपेतं सुकरं च मनोहरं दशाङ्गुणोपेतं सुकरं च मनोहरं कपिनाथसंयुक्तं धूपोऽयमिष्टं तीयगुरुता अटबेट दशाङ्गुणोपेतं सुकरं च मनोहरं कपिनाथसंयुक्तं धूपोऽयमिष्टं आग्नेयं सर्वदेवानां धूपोऽयमिष्टं धूपमाग्रापयामि धूपदीपान्तरमुखेन शुद्ध आचमनं समर्पयामि आचमनान्तरं भूर्भुवस्सुः नैवेद्यं या फलनीर्याफला पुष्पायाः पुष्पनेः तदा सपुण्डरीकानि समुद्रस्थ गृहायने प्रमोदकेन स्तपयामि सत्यं तरतेन प्रशिञ्चामि अमृतमस्तं दोपस्त्वाणाय स्वाव्याणाय सौदानाय समानाय सब्रह्मणे स्वाहा मध्ये मध्ये पाणि समर्पयामि उत्तराभौषणं समर्पयामि पादाहस्तप्रक्षालनं समर्पयामि शुद्धाजं समर्पयामि नैवेद्यान्तర उत्तरा नीराजनं दर्शयामि नीराजनाనికి తట్ట తీసుకో కర్పూరం ఎక్కడ ఉందైనా ओम हिरण्यपात्रं मरोपूर्णं ददाति मृग्योदानेति एकदा ब्रह्मनिर्माण आयुस्तेजो ददाति विघ्नेश्वर गोविंद गोविंद जय बोलो गणेश महाराज की जय पूर्णवास्तु ब्रह्मण देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि
आवाहयामि आसनं दर्पयामि पादयोः पाद्यं दर्पयामि हस्तयोः अर्घ्यं दर्पयामि मुखे आचमनीयं दर्पयामि औदार्घ्येन स्नानं दर्पयामि आप्यायस्तसमेत देवस्तस्त्वं विष्णुं भावसङ्गते क्षीरेण स्तवयामि दधिक्रावन्नो अगाधं दुस्तोरस्तस्तवाजिनः सुरभिनोमुखाकर्पण आयोगं चितारितोज्ञास्तवयामि शुक्रमसि ज्योतिरसि तेजोसि देवोपस्तवितो पुनः त्वच्चिद्रेण पवित्रेण सौसूर्यसरस्वभिः आज्येन स्तवयामि ओम पुण्याहं दीर्घमाय रस्तो शिवा आपस्तंतो सोमनस्तमस्तु अक्षतं चारिष्टं चास्तु गन्धाः पान्तो सुमङ्गल्यं चास्तु अक्षतापान्तो शस्त्रेण सत्तो ताम्बूलानि पान्तो यं कृत्वा सर्ववेदज्ञाक्रियाकर्माकर्मारम्भाः शिवाशोभनावृत्तन्तिरमहमङ्कारमालिं कृत्वा भवद्विरणुद्धारः पुण्यं पुण्याहं वाचयिष्ये वाच्यतां भद्रं कन्ये विस्तृण्याम देवाः भद्रं पश्येम शबरियत्राः तिरे रङ्गे ये सुष्टुवागुं सस्तनूभिः यसेम देवहितं विरायुः सस्तनीन्द्रो बुद्धस्रवाः सस्तन पूषा विश्ववेदाः सस्तनो अरिष्टनेमिः सस्तनो बृहत्प्रददातु सवितापश्चात् आदु सवितापुरस्तात् आदु सवितातरात् आदु सवितानसूतु सर्वतादिगुं नवो नवो बोधिजाय मानवस्नां केतुस्वामित्यग्रे भागं देवीभ्यो दात्तान्वन्द्रमा आत्र दीर्घमायुः आवुन्दन्तु जीवसे दीर्घायत्वाय वर्चसे यस्तारदाकीर्णामन्यमाणो मत्यं मत्योजो हवीमीयसो अस्मादरेहि कणवस्योणं सपुत्रिनं गोमन्तकं त्रयन्तकं स्वस्ति सन्त्वासिञ्चामि यजुषापजामाय दन्त्या समाहितमनस्मः शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु अभिज्ञमस्तु आयुष्यमस्तु स्वस्तिस्तु शिवं कर्मास्तु कर्म वेद धन धान्य समृद्धिरस्तु ఇష్ట సంపదస్తు తీసుకొని ఇట్లా అట్లా వేసి ఈశాన్యం బహిర్దేశి అక్కడ ఆ సైడ్కి ఇట్లా ఈశాన్యం బహిర్దానిపైన పువ్వు పెట్టు ఈశాన్యం బహిర్దేశే అరిష్టమస్తు యత్పాపం తత్పరిహతమస్తు శుచి వోహ వ్యామృత శుచే నాగం సత్తు రిదౌణాంబనం తమ ఆపచనం